ಸುರಸಸುಬೋಧ ವಿಶ್ವಮನೋಜ್ಞ ಲಲಿತಾ ಹೃದಯ ರಮಣೀಯ ಅಮೃತವಾಣಿ ಸಂಸ್ಕೃತ ಭಾಷಾ ನೈವ ಕ್ಲಿಷ್ಟಾ ನ ಚ ಕಠಿಣ. ಇಯಂ ದೇವಭಾಷಾ ಗೀರ್ವಾಣವಾಣಿ ದೇವವಾಣಿ ಅಮೃತಭಾಷಾ ಇತ್ಯಾದಿಭಿಃ ನಾಮಭಿಃ ಕಥ್ಯತೆ. ಇಯಮೇವ ಭಾಷಾ ಸರ್ವಾಸಾಂ ಭಾರತೀಯಭಾಷಾಣಾಂ ಜನನಿ, ಭಾರತೀಯಸಂಸ್ಕೃತೇಃ ಪ್ರಾಣಸ್ವರೂಪ, ಸರ್ವಾಸ್ವಪಿ ವಿಶ್ವಭಾಷಾಸು ಪ್ರಾಚೀನತಮ ಸರ್ವಮಾನ್ಯ ಚ ವರ್ತತೆ. ಸಂಸ್ಕೃತೋತ್ಸವೆ ಭವತಾಂ ಸರ್ವೇಷಾಂ ಕೃತೆ ಸ್ವಾಗತಂ ವ್ಯಾಹರಾಮಿ. ಸಮಗ್ರೆ ವಿಶ್ವೆ ಸಂಸ್ಕೃತದಿನಂ ಉತ್ಸವರೂಪೇಣ ಪ್ರಚಲನ್ ಅಸ್ತಿ. प्रतिवर्षं श्रावणपूर्णिमादारभ्य 7 दिनपर्यन्तम् अयम् उत्सवः आचर्यते. अस्माकं विद्यालयेपि प्रतिसंवत्सरं संस्कृतसप्ताहस्याचरणम् आनन्देन उत्साहेन च क्रियते. इदानीम् अस्माकं शालायाः निदेशिकावर्याः संस्कृतसप्ताहम् उद्दिश्य किञ्चित् भाषितुं प्रार्थयामि. तदनन्तरम् अस्माकं पुरस्तात् मित्रगणैः गायनं क्रियते. सुप्रभातं. सर्वेभ्यः संस्कृतसप्ताहस्य शुभाशयः. This year, August 22nd, is being observed as World Sanskrit Day. It is also known as Vishwa Sanskrita Dinam. The first commercial Sanskrit film was released on August 22nd, 2021. The aim of this film is to revive and promote Sanskrit. The whole week around Sanskrita Dinam is earmarked as Sanskrit Week. Sanskrit language is also known as Devavani, which means God's language. Sanskrit Day and Sanskrit Week are celebrated to popularize this ancient language. It is the oldest language in the world and is regarded as the mother of all Indian languages. This is because most Indian languages have their roots in Sanskrit. Yet, it is rarely used in our common conversation. However, there are 2 exceptions. All the villagers in Mattur of Shimoga district of Karnataka speak Sanskrit eloquently in their day-to-day affairs. The state of Uttarakhand has Sanskrit as its official language. Sadly, its usage ends here. Our Sanskrit department is doing yeoman service in trying to revive this Devavani. I wish the Sanskrit faculty and Sanskrit students all the best in all their endeavors. Dhanyavadaha. Shubham Bhavatu.
सुप्रभातम्। सर्वेभ्यः संस्कृतसप्ताहस्य शुभाशयाः। अद्य संस्कृतसप्ताहस्य आचरणे द्वितीयदिने स्मः। संस्कृतकथा साहित्ये नीतिकथा महत्तमं स्थानं भजन्ते। नीतिकथासु पञ्चतन्त्रं श्रेष्ठमिति परिगण्यते। अस्य ग्रन्थस्य रचयिता विष्णुशर्मा। मित्रभेदः, मित्रसम्प्राप्तिः, काकोलुकीयं, लब्धप्रणाशः, अपरीक्षितकारकं चेति पञ्चतन्त्राणि। अद्य वयम् एकां संस्कृतकथां शृण्मः। सिंहः शशः च। एकस्मिन् वने एकः सिंहः अवसत्। सः सर्वान् दृष्ट्वा स्वबलस्य प्रशंसां करोति स्म। सः सर्वान् पशून् अपीडयत्। एकदा तत्र एकः शशः आगतः। सिंहः अपृच्छत्, कः भवान्? शशः अवदत्, अहं चषः। यः मां पीडयति अहं तस्य पादं भञ्जयामि। सिंहः हसित्वा अवदत्, ह अहं सिंहः, अहं वृषां पीडयामि त्वाम्। शशः अवदत्, अरे त्वं तु साधारणः। समीपे एकस्मिन् कूपे महापराक्रमी सिंहः वसति। सः एव वनस्य साम्राट्। सिंहः अपृच्छत्, सः कः, यः मत्तः बलवान्? दर्शयताम्। शशः तं कूपस्य समीपम् अनयत्। शशः तम् अन्तः द्रष्टुम् अकथयत्। यदा सिंहः कूपस्य अन्तः दृष्टवान् तत्र सः स्वप्रतिबिम्बम् अपश्यत्। सः तम् अन्यं सिंहः इति मत्वा अकथयत्, कः त्वं? स्वप्रतिशब्दम् अशृणोत्। कः त्वं? प्रतिशब्दः ततोपि भीकरः आसीत्। सिंहः अवदत्, अहं वनराजः सिंहः, अहमेव बलवान्। पुनः प्रतिशब्दः तथैव अवदत्। एतत् दृष्ट्वा शशः अहसत्। सिंहः झटिति कूपे अकूर्दत्। परन्तु कूपे कोऽपि अन्यः मृगः न आसीत्। सिंहः पादभग्नः जले निमग्नः जातः। शशः अवदत्, ज्ञातं किं यत् बुद्धेः बलं कियत् इति। अस्याः कथायाः नीतिः बलात् बुद्धिः करियसि। कथा सम्यक् अस्ति खलु? एवमेव अस्माभिरपि बुद्धेः उपयोगः करणीयः। अवसराय धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। हरि ओम्, सुप्रभातम्। सर्वेभ्यः संस्कृतसप्ताहस्य शुभाशयः। अद्य संस्कृतसप्ताहस्य आचरणे तृतीयदिने स्मः। अद्य वयं रामायणस्य श्रेष्ठपुत्रः श्रवणः इति पितृभक्तिपरकम् एकं लघुनाटकं पश्यामः। अभिनेतारः श्रवणः, श्रेयस्कार्तिकः, श्रवणस्य पिता रामनारायणः, श्रवणस्य माता चिन्मयीभट्टः, दशरथः, सत्कीर्तः। श्रवणः एकः पितृभक्तः पुत्रः आसीत्। तस्य पितरौ अन्धौ वृद्धौ च आस्ताम्। तौ तीर्थभ्रमणं कर्तुम् ऐच्छताम्। परं कथं गन्तुं शक्यौ इति माता श्रवणं पृच्छति। प्रथमदृश्यम्। मातः, अलं चिन्तय, अहं युवयोः इच्छां पूरयिष्यामि। पुत्र, कथम् आवां द्वावेव नेष्यसि? तीर्थानि तु दूरे सन्ति। पितः, अहमेकां विहङ्गिकां रचयिष्यामि। विहङ्गिके एकस्मिन् पार्श्वे भवतं, द्वितीयपार्श्वे मातरं च उपवेशयिष्यामि। स्कन्धेन च तीर्थात् तीर्थं नेष्यामि। पुत्र, धन्यवावां त्वम् आवाम् अन्धौ पूर्णभक्त्या सेवसे। श्रवणः विहङ्गिकां रचयितुं गच्छति। विहङ्गिकां रचयित्वा कानिचित् फलानि आनयति। पितरौ, एतानि फलानि सन्ति, युवां खादतम्। एषोऽस्ति विहङ्गिका, युवां एतस्याम् उपविशति। श्रवणः पितरौ विहङ्गिकायाम् उपवेशयति। विहङ्गिकामुत्थाप्य शनैः शनैः चलति। सायंकालः भवति। श्रवणः विहङ्गिकाम् एकस्य वृक्षस्य अधः स्थापयति। पुत्र, श्रान्तोऽसि, कानिचित्
फलानि खादित्वा विश्रामं कुरु। यथा भवान् इच्छति अहं समीपे गत्वा फलानि आनेष्यामि। फलानि खादित्वा सर्वे विश्रामं कुर्वन्ति, रात्रौ तत्रैव स्वपन्ति। प्रभातः सञ्जातः, पिता श्रवणम् आह्वयति। पुत्र, पिपासाकुलोऽस्मि, जलमानय। पिपासा बाधते, यदि कष्टं न स्यात् तर्हि जलं शीघ्रम् आनय। आवां धन्योऽस्मः। सरयनदी समीपे एव वहति, अधुनैव गत्वा जलमान्येष्यामि। युवयोः सेवं कष्टं नास्ति, आनन्दमेवानुभवामि। पात्रं गृहीत्वा नद्यां जलं पूरयति, तदैव एकः बाणः तस्य हृदयं विद्धयति। तस्य क्रन्दनं श्रुत्वा राजा दशरथः तत्र प्रविशति। अहो, किं कृतं मया? कसिचित् दीनः मम बाणेन हतः। बाला, त्वं कः असि? अत्र किं करोषि? मम अन्धाभ्यां पितृभ्यां जलं नेतुम् अत्र आगतः, परं क्रूरं त्वं मां बाणेन हतवान्। वराकौ मम पित्रौ पिपासाकुलौ मम प्रतीक्षां करिष्यति। मया अज्ञानात् अपराधः कृतः। पात्रे जलपूर्णशब्दं श्रुत्वा अहं तत् गजस्य शब्दमिति चिन्तयित्वा बाणम् अमुच्याम्। अधुना किं करोमि? मां क्षमस्व। कुत्र स्तः तव पितरौ? पिपासाकुलौ तौ तत्र वृक्षस्य अधः उपविष्टौ। तौ कथ्य सर्वं वृत्तान्तं। तीव्रवेदना, सोढुं न शक्नोमि। श्रवणः प्राणान् त्यजति। आर्य, बहुकालः गतः, अधुना यावत् श्रवणः न आगतः, अहं चिन्तातुरास्मि। आम् प्रिये, पिपासायाः अधिकं मामपि एषा एव चिन्ता बाधते। शनैः शनैः दुःखितमनसः श्रवणपितरौ उपसृत्य। भगवान्, किं भवान् जलं पातुमिच्छति? को भवान्? मम पुत्रः श्रवणः कुत्र अस्ति? भवान् किमर्थं जलमानीतवान्? शीघ्रं कथयतु। क्व? मम पुत्रः श्रवणः, शीघ्रं वदतु, शीघ्रं वदतु। मातः, अहम् अयोध्या नृपः दशरथोऽस्मि। अज्ञानात् मम बाणेन पितृभक्तस्य श्रवणस्य मृत्युः अभवत्। मम अपराधः अक्षम्यः इति सम्यक् जानामि। भवतो हि दुःखमपि जानामि, अतः भवतो कामपि आज्ञां पालयितुं तत्परोऽस्मि। हा, श्रवणः, मे पुत्र श्रवणः, त्वं कुत्र असि? त्वं विना अहं प्राणं न धारयामि। भूमौ पतति, प्राणान् त्यजति। हे राजन्, यथा पुत्रवियोगेन आवयोः मृत्युः भवति, तथैव तव मृत्युरपि भवेत्। हा श्रवण, त्वामेव सोऽपि प्राणान् अनुगच्छामि। त्यजति। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। सुप्रभातं सर्वेभ्यः। संस्कृतसप्ताहस्य शुभाशयाः। वयं संस्कृतसप्ताहस्य चतुर्थदिने स्मः। भारतीये इतिहासे केचन तपसा ज्ञानेन ग्रन्थरचनेन प्रसिद्धाः अभवन्। एवमेव संस्कृतसाहित्ये अपि संस्कृतभाषायाः विकासार्थं बहवः निष्कामभावेन मनसा वाचा कर्मणा च कार्यार्थाः अभवन्।
तेषु ऋषयः मुनयः दार्शनिकाः कवयः इति बहु मन्यन्ते। अद्य वयं संस्कृतभाषायां देदीप्यमानौ महापुरुषौ पाणिनिकालिदासयोः विषये किञ्चित् ज्ञास्यामः। धन्यवादः। निरीक्षोऽहम् अद्य महर्षिपाणिनेः विषये वक्तुमिच्छामि। येनाक्षरसमम्नाय अधिगम्य महेश्वरात् कृतं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। पाणिनिः महान् वैयाकरणः अस्ति। पाणिनेः कालः क्रिस्तपूर्वः 7th शताब्दः। तस्य माता दाक्षी, पिता पणिनः इति, अतः तस्य नाम पाणिनिः इति अभवत्। शालतुर्यः दाक्षीपुत्रः इत्यपि नाम्नि स्तः। पाणिनिः वैयाकरणानां प्रातः स्मरणीयः मुनिः। न केवलं वैयाकरणानाम् अपितु सर्वे संस्कृतज्ञानां, यतः तस्मात् पूर्वतनानाम् ऐन्द्रं चान्द्र अपि शालादीनां व्याकरणशास्त्राणि स्वयमतीत्य तानि असमग्राणि च परिभाव्य नव समग्रं विश्वजनीनं च व्याकरणं कर्तुं परमेश्वरस्य तपः करोत्। पाणिनेः तपसा सन्तुष्टः परशिवः ताण्डवं नाट्यम् अकरोत्। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धा एतद्विमर्शे शिवसूत्रजालम्। एवं 14 महेश्वरस्य ढक्कया प्राप्य नूतनं व्याकरणं रचयामास। सः ग्रन्थः एव 8 अध्यायी। 8 अध्यायेषु 400 सूत्राणि रचितवान्। अतः वैयाकरणाः प्रतिदिनं पाणिनिं स्मरन्ति। वयमपि शिरसा नमः मनसा स्मरामश्च। कमले कमलोत्पत्तिः श्रूयते न तु दृश्यते बाले तव मुखाम्भोजे कथम् इन्दीवरद्वयम्। नमो नमः। अहं रवितेजसः। उपमा कालिदासस्य इति आभाणकं प्रसिद्धमेव। को व न जानाति कालिदासस्य नाम। न केवलं भारतवर्षे विदेशे अपि महाकवि कालिदासस्य संस्कृतसाहित्यं सुप्रसिद्धम् अस्ति। कविकुलगुरुः कालिदासः इन्दूरिव प्रकाशते। अयं महाकविः काशीशिरोमणिः कविसाम्राटः इत्यादिभिः नामाभिः अलङ्करोति। यथा आङ्ग्लसाहित्ये शेक्स्पियरस्य स्थानं तथैव संस्कृतसाहित्ये महाकवे कालिदासस्य स्थानमस्ति। अयं प्राचीनकालस्य राष्ट्रकविरुच्यते। अस्य अभिज्ञानशाकुन्तलं, रघुवंशं, मेघदूतं, कुमारसम्भवः, मालविकाग्निमित्रं, विक्रमोर्वशीयं, ऋतुसंहारः इति एते ग्रन्थाः सुप्रसिद्धाः सन्ति। एताः सर्वाः अद्वितीयाः कृतयः संस्कृतसाहित्ये अमूल्यनिजरूपेण वर्तन्ते। तस्य काव्ये काश्मीरात् आकन्याकुमारीं, द्वारिकायाः आपृज्योतिषम्, अपूर्व स्वाभाविकं च सौन्दर्यवर्णनम् उपलभ्यते। एवमेव कन्नडभाषायां कविरत्नकालिदास इति अस्य नाम्नि चलनचित्रमपि निर्मितमस्ति। तर्हि कुतः विलम्बः? अद्यारभ्य संस्कृतसाहित्यं पठामः। आगच्छन्तु। धन्यवादः।
वाचिकं सर्ववाङ्मयम् आहार्यं चन्द्रतारादीतं नुमः सात्विकं शिवम् सर्वेभ्यः नमो नमः। सुप्रभातम्। सर्वेभ्यः संस्कृतसप्ताहस्य शुभकामनाः। भरतनाट्यं नृत्यप्रकारेषु अन्यतमम्। भरतनाट्यस्य प्रणेता अस्ति भरतमुनिः। एतत् नाट्यं भारतस्य शास्त्रीयनृत्यपद्धतिः। भरतनाट्ये यानि अक्षराणि विद्यन्ते तानि भावशब्दात् भकारः, रागशब्दात् रकारः, तालशब्दात् तकारः च स्वीकृतः। एवं भरतनाट्ये भावरागतालनृत्याणां सङ्गमः भवति। भरतनाट्यम् अधिकतया तमिळ्नाडुराज्ये प्रसारिता। इदानीं भारतस्य कीर्तिं न केवलं भारते अपि च अविश्वे एषा पद्धतिः प्रसारिता। एतत् नाट्यशास्त्रीं संस्कृतभाषायाम् एव अस्ति इति अस्माकं सौभाग्यम्। संस्कृतसप्ताहस्य अङ्गतया अस्माकं मित्राणि भरतनाट्यं कर्तुम् उत्सुकाः सन्ति। आगच्छन्तु पश्यामः भरतनाट्याधारितम् एकं नृत्यम्। मनसा सततं स्मरणीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं मनसा सततं स्मरणीयम्। भोगभवने रमणीयं न च सुखशयने शयनीयं भोगभवने रमणीयं न च सुखशयने शयनीयम् अहर्निशं जागरणीयं लोकहितं मम करणीयम् अहर्निशं जागरणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं मनसा सततं स्मरणीयम्। सुप्रभातम्। सर्वेभ्यः संस्कृतदिनस्य शुभाशयः। Sanskrit is one of the most ancient language. It is the greatest treasure we have from ancient India, which contains the earliest literature in the world. All the Hindu mythological mantras are written in Sanskrit. It is not only in India, but in the entire world, the foreign universities, they have Sanskrit as one of the subject. Children, let me tell you on this day, Sanskrit slok. Sukharthina kuto vidya nasati vidyarthina sukham. Sukharthi va tyaje vidyam vidyarthi va tyaje sukham. Which means there is no knowledge for the seekers of comfort and no comfort for the seekers of knowledge. A seeker of comfort should give up knowledge and a seeker of knowledge should give up from comfort. So my dear children, if you want to gain knowledge, if you want to learn more things, you have to come out of your comfort zone, experience it and see what changes
you can achieve. And you can lead the world keeping those things in mind. Once again, a happy Sanskrit week to all of you. Dhanyawad. वयं सर्वे अस्मिन् सप्ताहे विविधानां संस्कृतकार्यक्रमाणां द्वारा संस्कृतसप्ताहम् आनन्देन आचरितवन्तः। तेषु संस्कृतगीतगायनं, कथाकथनं, नाटकं, श्रेष्ठपुरुषयोः परिचयप्रदानं, नृत्यम् अन्यतमाः। कार्यक्रमभागं गृहीतुभ्यः धन्यवादान् अस्माकं संस्कृतविभागपक्षतः शालापक्षतः समर्पयामि। संस्कृतसप्ताहम् उपलक्ष्य भाषितवद्भ्यां महोदय ग्रेस सीडी वर्यायै एवं श्रीमती जयंती नायर वर्यायै च धन्यवादान् अस्माकं संस्कृतविभागपक्षतः शालापक्षतः समर्पयामि। संस्कृतसप्ताहस्य आचरणे परिचयता परोक्षयता सहायं कृतवद्भ्यः सर्वेभ्यः अध्यापकेभ्यः धन्यवादान् संस्कृतविभागः पक्षतः मत्पक्षतः समर्पयामि। संस्कृतसप्ताहस्य आचरणे प्रत्यक्षता परोक्षता सहायं कृतवद्भ्यः संस्कृतशिक्षकेभ्यः धन्यवादान् मत्पक्षतः शालापक्षतः समर्पयामि। अवकाशाय धन्यवादान् समर्पय विरमामि। एतां संस्कृतभारतीं वयं सदा पठामः, पाठयामः, प्रचारयामः। तद्वारा वयमपि सुसंस्कृताः भवामः। वन्दे संस्कृत